श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुर्दशः सर्गः। यक्षरावणयुद्धे यक्षनाशः। ततस्तु सचिवैः सार्धं षड्भिर्नित्यं बलोद्धतैः महोदरप्रहस्ताभ्यां मारीचशुकसारणैः धूम्राक्षेण च वीरेण नित्यं समरगृध्नुना संवृतः प्रययौ श्रीमान् क्रोधाल्लोकान् दहन्निव। पुराणि स नदीः शैलान् वनान्युपवनानि च अतिक्रम्य मुहूर्तेन कैलासं गिरिमागमत्। सन्निविष्टं गिरौ तस्मिन् राक्षसेन्द्रं निशम्यतो युद्धेत्यर्धकृतोत्साहं दुरात्मानं समन्त्रिणम्। यक्षानसेकुः संस्थातुं प्रमुखे तस्य रक्षसः राज्ञो भ्रातेति विज्ञाय गता यत्र धनेश्वरः। ते गत्वा सर्वमाचख्युः भ्रातुस्तस्य चिकीर्षितम् अनुज्ञाता ययुर्हृष्टाः युद्धाय धनदेन ते। ततो बलानां संक्षोभः व्यवर्धत महोदधेः तस्य नैऋतराजस्य शैलं सञ्चालयन्निव। ततो युद्धं समभवत् यक्षराक्षससङ्कुलं व्यथिताश्चाभवंस्तत्र सचिवा राक्षसस्य ते। स दृष्ट्वा तादृशं सैन्यं दशग्रीवो निशाचरः हर्षनादान् बहून् कृत्वा सक्रोधादभ्यधावत। ये तु ते राक्षसेन्द्रस्य सचिवा घोरविक्रमाः तेषां सहस्रमेकैकं यक्षाणां समयोधयन्। ततो गदाभिर्मुसलैः असिभिः शक्तितोमरैः हन्यमानो दशग्रीवः तत्सैन्यं समगाहत। स निरुच्छ्वासवत् तत्र वध्यमानो दशाननः वर्षद्भिरिव जीमूतैः धाराभिरवरुध्यत। न चकार वृथां चैव यक्षशस्त्रैः समाहतः महीधरैवाम्भोदैः धाराशतसमुक्षितः। स दुरात्मा समुद्यम्य कालदण्डोपमां गदां प्रविवेश ततः सैन्यं नयन् यक्षान्यमक्षयम्। स कक्षमिव विस्तीर्णं शुष्केन्धनमिवाकुलं वातेनाग्निरिवायत्तः यक्षसैन्यं ददाह तत्। तैस्तु तत्र महामात्यैः महोदरशुकादिभिः अल्पावशेषास्ते यक्षाः कृतावातैरिवाम्बुदाः। केचित् समाहता भग्नाः पतिताः समरक्षितौ ओष्ठांश्च दशनैस्तीक्ष्णैः अदशन् कुपितारणे। श्रान्ताश्चान्योन्यमालिङ्ग्य भ्रष्टशस्त्रारणाजिरे सीदन्ति च तदा यक्षाः कूला इव जलेनः।
हतानां गच्छतां स्वर्गं युध्यतां पृथिवीतले प्रेक्षतां ऋषिसङ्घानां न बभूवान्तरं दिवि भग्नां स्तुतान् समालक्ष्य यक्षेन्द्रांस्तु महाबलान् धनाध्यक्षो महाबाहुः प्रेषयामास यक्षकान् एतस्मिन्नन्तरे राम विस्तीर्णबलवाहनः प्रेषितोऽन्यपतध्यक्षः नाम्ना संयोधकण्टकः तेन चक्रेण मारीचः विष्णुने वर्णे हतः पतितो भूतले शैलात् क्षीणपुण्य इव ग्रहः ससंज्ञस्तु मुहूर्तेन स विश्रम्य निशाचरः तं यक्षं योधयामास स च भग्नः प्रदुद्रुवे ततः काञ्चन चित्रांगं वैडूर्यरजसोत्क्षितं मर्यादां प्रतिहाराणां तोरणान्तरमाविशत् तं तु राजन् दशग्रीवं प्रविशन्तं निशाचरं सूर्यभानुरिति ख्यातः द्वारपालो न्यवारयत् स वार्यमाणो यक्षेण प्रविवेश निशाचरः यदा तु वारितो राम न व्यतिष्ठत् स राक्षसः ततस्तोरणमुत्पाट्य तेन यक्षेण ताडितः रुधिरं प्रस्रवन् भाति शैलो धातुस्रवैरिव स शैलशिखराभेण तोरणेन समाहतः जगामनक्षतिं वीरः वरदानात् स्वयंभुवः तेनैव तोरणेनाथ यक्षस्तेनाभिताडितः नादृश्यत तदा यक्षः भस्मीकृततनुस्तदा ततः प्रदुद्रुवुः सर्वे दृष्ट्वा रक्षः पराक्रमं ततो नदीर्गुहाश्चैव विविशुः भयपीडिताः त्यक्तप्रहरणाः शान्ताः विवर्णवदनास्तदा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 14 सर्गः।